दशकम् 87 कुचेलोपाख्यानम्। कुचेलनाम भवदत्सदित्यतां गदत्सदान्दीवनिमन्दिरे द्विजः त्वदेकरागेण धनादिनिस्पृको दिनानि निन्ये प्रजमीगृहाश्रमी समानशीलाभि तदीयवल्लभा तदैव नो चित्तजयं समेयुषि कदाचिदूजे बदवृत्तिलब्धये रमापदि किं न सदा निषेव्यते इदीरितोऽयं विजयाशुदात्तया जुगुप्समानो विधने मदावहे तदा त्वधा लोकन कौतुकाव्ययौ वहन् पडान्ते ऋदुकानुपायनं गतोऽयमाचार्य मयिं भवत्पुरीं गृहेषु क्षैभ्या भवनं समेयिवान् प्रविश्य वैकुण्ठम् इवापनिर्वृतिं तवादि सम्भावनयातु किं पुनः प्रपूजितं तं प्रियया च वीजितं करे गृहीत्वा कलयस्फुराकृतं यदिन्दनार्थं गुरुदारचोदितैः अवस्तु वर्षं तदमर्षिकानने प्रभादुषोऽस्मात् पृथुकम्बलादद प्रगृह्य मुष्टौ स्वगृहादिदे त्वया कृतं नन्वियतेति सम्भ्रमाद् रमाखिलोऽप्येत्यकरं रुरोदते भक्तेषु भक्तेन स मानितस्त्वया पुरीं वसन्नेकनिशं महासुखम् पदावरेद्युर्द्रविणं विनाययौ विचित्ररूपस्तव कल्वनुग्रहः यदि ह्ययाचिष्यमदास्यदच्युतो वदामि भार्यां किमिरिं व्रजन्नसौ त्वदुक्तिलीलास्मिदमग्रदी पुनः क्रमादपश्यन्मणिप्रमालयम् किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः सदस्य वल्लभां सखीपरीतां मणिकेमभूषितां बुबोधत त्वत्करुणामहाद्भुतां सरत्नशालासु प्रसन्नभिस्वयं समुन्नमद्भक्तिमरोवृतं ययौ त्वमेव मा पूरित भक्तवाञ्छितो वरुल्पुराधीशहरस्वमे गतान् ॐ श्रीकुचेलप्रियने नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।